श्रीमद् वाल्मीकि रामायणं बालकाण्डं चतुर्विंशः सर्गः विश्वामित्र कृतसरयू वर्णनं ताटकावृत्त निवेदनं तद्वद सूचनञ्च ततः प्रभाते विमले कृताग्निक मरिन्दमो विश्वामित्रं पुरस्कृत्य नद्यास्तीरमुपागतौ ते च सर्वे महात्मानौ मुनयः संशितव्रताः उपस्थाप्य शुभां नावं विश्वामित्रमताभ्रुवन् आरोहतु भवान् नावं राजपुत्र पुरस्कृतः अरिष्टं गच्छ पन्तानं मा भूत्कालस्य पर्ययः विश्वामित्रस्ततेत्युक्त्वा नानृषीन् प्रतिपूज्य च ततारसहितस्ताभ्यां सरितं सागरङ्गताम् तत्र शुश्राव वै शब्दं तोयसं संरम्भवर्धितं मध्यमागम्यतो यस्य तस्य शब्दस्य निश्चयम् ज्ञातु कामो महातेजा सह रामकनीयसा अथ रामसरिन्मध्ये पप्रच्छ मुनिपुङ्गवं वारिणो भिद्यमानस्य किमयं तुतुलो ध्वनिः राघवस्य वचः श्रुत्वा कौतूहलसमन्वितं कथयामास धर्मात्मा तस्य शब्दस्य निश्चयं कैलासपर्वते राम मनसा निर्मितं परं ब्रह्मणा नरशार्दूल तेनेदं मानसं सरः तस्मात् शुश्रावप्सरसः सायोध्यायाम् उपगुहते सरः प्रवृत्ता सरयूः पुण्या ब्रह्मसरश्च्युता तस्यायमतुलशब्दो जाह्नवीमभिवर्तते वारिसङ्क्षोभजो राम प्रणामं नियतः कुरु ताभ्यां तु तावुभौ कृत्वा प्रणाममतिधार्मिकौ तीरं दक्षिणमासाद्य जग्मतुर्लघुविक्रमौ सवनं घोरसङ्काशं दृष्ट्वा नरवरात्मजः प्रहतमैक्ष्वाकः पप्रच्छ मुनिपुङ्गवम् अहो नवमिदं दुर्गं झिल्लिकागण संयुतं भैरवैश्वापदैकीर्णं शकुन्तैर्दारुणारवैः नानाप्रकारैश्शकुनैर्वाष्यद्भिर्भैरवस्वनैः सिंहव्याघ्रवरागैश्च वराहैश्च वारणैश्चापि शोभितं धवाश्वकर्णककुभै भिल्वतिन्दुकपाटलैः सङ्कीर्णं बदरीभिश्च किन्विधं दारुणं वनं तमुवाच महातेजा विश्वामित्रो महामुनिः श्रूयतां वत्सकाकुत्स्थ यस्यैतद्दादृणं वनम् एतौ जनपदौ स्फीतौ पूर्वमास्तां नरोत्तम मलदाक्ष करूपाश्च देवनिर्माणनिर्मितौ पुरा वृत्रवधे राम मलेन समभिप्लुतं पुरा वृत्रवधे राम मलेन समभिप्लुतं क्षुधा चैव सहस्राक्षं ब्रह्महत्या समाविशत् तमिन्द्रं मलिनं देवा ऋषयश्च तपोधनाः कलशै स्नापयामासुर्मलं चास्य प्रमोचयन् इह भूम्यां मलं दत्त्वा देवाकारुषमेव च शरीरजं महेन्द्रस्य ततो हर्ष प्रपेदिरे शरीरजं महेन्द्रस्य ततो हर्षं प्रपेदिरे निर्मला निष्करुषश्च शुद्ध इन्द्रो यथा भवन् ततो देशस्य सुप्रीतो वरं प्रादादनुत्तमम् इमौ जनपदौ स्फीतौ
ख्यातिं लोके गमिष्यतः मलदाश्च करुषाश्च ममाङ्गमलधारिणौ साधु साध्विति तं देवापाकशासनमब्रुवन् देशस्य पूजां तां दृष्ट्वा कृतां शक्रेण धीमता एतौ जनपदौ स्फीतौ दीर्घकालमरिन्दम मलदाशकरुषाश्च मुदिता धनधान्यतः कस्याचित्त्वत्कालस्य यक्षिणी कामरूपिणी बलं नागसहस्रस्य धारयन्ति तदाह्यभूत् ताटका नाम भद्रन्ते भार्या सुन्दस्य धीमतः मारीचो राक्षसः पुत्रो यस्या शक्रपराक्रमः वृत्तबाहुर्महाशीशो विपुलास्य तनुर् महान् राक्षसो भैरवाकारो नित्यं त्रासयते प्रजाः इमौ जनपदौ नित्यं विनाशयति राघव मलदाशकरुषाश्च ताटका दृष्टचारिणी सेयं पन्तानमावृत्य वसत्यत्यर्धयोजने अत एव च गन्तव्यं ताटकायावनं यतः स्वबाहुबलमाश्रित्य जहीमां दुष्टचारिणीं मन्नियोगादिमं देशं कुरु निष्कण्टकं पुनः नहि कश्चिदिमं देशं शक्तो ह्यागन्तुमीदृशम् यक्षिण्या घोरया राम उत्सादितमसह्यया एतत्ते सर्वमाख्यातं यथैतद्दारुणं वनं यक्ष्या चोत्सादितं सर्वम् अद्यापि न निवर्तते इत्याशे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे चतुर्विंशः सर्गः।